तीरे वराह मंडले वराह क्षेत्रे राजकनिका मंडले भारीगदा ग्रामे देव ब्राह्मण अग्नि सन्निधो मुद्गलस्य गोत्र श्रीमत् श्रीमान नित्यानंद वीरवरमाहं मुद्गलस्य गोत्राया मत धर्म पत्नी सुरमा मन्या आवयोर दम्पत्यो अन्यत्र अपत्यादि स्वकर्मस्य सपरिवारस्य तथा च काश्यपादि नानागोत्राणां सर्वेषां ग्रामजनानां सर्वेषां जनपदस्थितनिवासिनां द्विपद चतुष्पद सहितानां श्रुति स्मृति पुराण भूतफलप्राप्त्यर्थं धर्म अर्थ काम मोक्ष चतुर्वर्ग पुरुषार्थ सिद्ध्यर्थं आदिभौतिक आध्यात्मिक आदिदैविक त्रितापदहनार्थं अन्यत्र आदित्यादि अवग्रहाणाम् अनुकूलता प्राप्त्यर्थं वयस्यत्र पञ्चरात्रज्ञ विधिना इष्टतामय द्विशला विशिष्ट नूतन गृह प्रतिष्ठा कर्मणि त्रिदिनात्मक राष्ट्रयज्ञ कर्मणि प्राक् दुर्गामाधव पूजा प्रत्यय गणपत्यादि देवतानां पूजा सप्तधान्य पंचगव्यादि सेचनानन्तरम् अन्यत्र भगवन् श्रीमान् नारायण तदंगीभूत यथाशक्ति आज्ञाहुति होम संकल्प आवाहन करिष्यामहे। एतत् कर्मणं त्वया भूर्भुवस्व गणपति पूज्यादि अष्टादश मंत्रिगुण पूजा वसुधारा आयुष मंत्र जप अभ्युदय भृत्य संकल्प अहं करिष्ये। अस्मिन् संकल्पक्रमणि फलसिद्धय सन्तो ओम तज्जागतो गौरी पद्मासनस्था सुरवती दयिता सहस्रसारा सुमेधा सावित्री देवमाता विजिता रिपुगणा देवसेना जयास स्वाहा श्रीभूति।